कृष्णाय नीलाय शिखिकण्डनिभाय च नमो नीलमधुकाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्रुतिजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः पौरुषगात्राय स्थूलरोमाय ते नमः नमो नित्यं क्षुदार्ताय नित्यतृप्ताय ते नमः नमो दीर्घाय शुष्काय कालदष्ट्र नमोऽस्तु ते नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः नमस्ते सर्वभक्षाय वलीमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करो भयदायिने अधो दृष्टे नमस्तेस्तु संवर्तक नमोऽस्तु ते नमो मदङ्गते तुभ्यम् निष्प्रभाय नमो नमः तपसा ज्ञानदेहाय नित्ययोगरताय च ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासिराद्यन्तुम् क्रकृदो हरसि तत्क्षणात् देवासुरमनुश्चाश्च सिद्धविद्याधरोरगाः नमः कृष्णाय नीलाय च नमो नीलमधुकाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्रुतिजटाय च नमो विशालनेत्राय शुष्कोदरभयानका नमः पौरुषगात्राय स्थूलरोमाय ते नमः नमो नित्यं क्षुदार्ताय नित्यतृप्ताय ते नमः नमो दीर्घाय शुष्काय कालदष्टनमोऽस्तु ते नमस्ते घोररूपाय दुर्निरीक्षाय ते सर्वभक्षाय वलीमुख नमोस्तुते ते सूर्यपुत्र नमस्तेस्तु भास्करो भयदायिने अधो दृष्टे नमस्तेस्तु संवर्तक नमोऽस्तु ते नमो मदङ्गते तुभ्यम् निष्प्रभाय नमो नमः ज्ञानादेहाय नित्ययोगरताय च ज्ञानचिक्षुर्नमस्ते स्तु कस्य पात्मजसूनवे तुष्टो ददासि हरसि तत्क्षणात् देवासुरमनुश्चा च सिद्धविद्याधरोरगाः नमः कृष्णाय नीलाय शिखिकण्डनिभाय च नमो नीलमधुकाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्रुतिजताय च नमो विशालनेत्राय शुष्कोदरभयानका नमः पौरुषगात्राय स्थूलरोमाय ते नमः नमो नित्यं क्षुदार्ताय नित्यतृप्ताय ते नमः नमो दीर्घाय शुष्काय कालदष्ट्र नमोऽस्तु ते नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः नमस्ते सर्वभक्षाय वलीमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करो भयदायिने अधो दृष्टे नमस्तेस्तु संवर्तक नमोस्तुते। ते नमो मदङ्गते तुभ्यम् निष्प्रभाय नमो नमः तपसा ज्ञानदेहाय नित्ययो गरताय च ज्ञानचिक्षुर्नमस्तेस्तु कस्य पात्मजसूनवे तुष्टो ददासिराद्यन्तुम् क्रकृदो हरसि तत्क्षणात् सिद्धविद्याधरोरगाः नमः कृष्णाय नीलाय शिखिकण्डनिभाय च नमो नीलमधुकाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्रुतिजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः पौरुषगात्राय स्थूलरोमाय ते नमः नमो नित्यं क्षुदार्ताय नित्यतृप्ताय ते नमः नमो दीर्घाय शुष्काय कालदर्ष्ट नमोऽस्तु ते नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः नमस्ते सर्वभक्षाय वलीमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करोभयदायिने अधो दृष्टे नमस्तेस्तु संवर्तक नमोऽस्तु ते नमो मदङ्गते तुभ्यम् निष्प्रभाय नमो नमः तपसा ज्ञानदेहाय नित्ययोगरताय च ज्ञानचक्षुर्नमस्तेस्तु कस्य पात्मजसूनवे तुष्टो ददासिराद्यन्तुम् क्रकृदो हरसि तत्क्षणात् देवासुरमनुष्ठाश्च सिद्धविद्याधरोरगाः नमः कृष्णाय नीलाय शिखिकण्डनिभाय च नमो नीलमधुकाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्रुतिजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः पौरुषगात्राय स्थूलरोमाय ते नमः नमो नित्यं क्षुदार्ताय नित्यतृप्ताय ते नमः नमो दीर्घाय शुष्काय कालदष्ट्र नमोऽस्तु ते नमस्ते घोररूपाय ीक्षाय ते नमः नमस्ते सर्वभक्षाय वलीमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करो भयदायिने अधो दृष्टे नमस्तेस्तु संवर्तक नमोऽस्तु ते नमो मदङ्गते तुभ्यम् निष्प्रभाय नमो नमः तपसा ज्ञानदेहाय नित्ययोगरताय च ज्ञानचिक्षुर्नमस्तेस्तु कस्य पात्मजसूनवे तुष्टो ददासिराद्यन्तुम् कृदो हरसि तत्क्षणात् देवासुरमनुष्टाश्च सिद्धविद्याधरोरगाः नमः कृष्णाय नीलाय शिखिकण्डनिभाय च नमो नीलमधुकाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्रुतिजटाय च नमो विशालनेत्राय शुष्कोदरभयानका नमः पौरुषगात्राय स्थूलरोमाय ते नमः नमो नित्यं क्षुदार्ताय नित्यतृप्ताय ते नमः नमो दीर्घाय शुष्काय कालदष्ट नमोऽस्तु ते नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः नमस्ते सर्वभक्षाय लीमुख नमोस्तुते ते सूर्यपुत्र नमस्तेस्तु भास्करो भयदायिने अधो दृष्टे नमस्तेस्तु संवर्तक नमोऽस्तु ते नमो मदङ्गते तुभ्यम् निष्प्रभाय नमो नमः ज्ञानदेहाय नित्ययोगरताय च ज्ञानचिक्षुर्नमस्ते स्तु कस्य पात्मजसूनवे तुष्टो ददासि राद्यन्तुम् हरसि तत्क्षणात् देवासुरमनुश्चा च सिद्धविद्याधरोरगाः नमः कृष्णाय नीलाय शिखिकण्डनिभाय च नमो नीलमधुकाय नीलोत्पलनिभाय च नमो देहाय दीर्घश्रुतिजताय च नमो विशालनेत्राय शुष्कोदरभयानका नमः पौरुषगात्राय स्थूलरोमाय ते नमः नमो नित्यं क्षुदार्ताय नित्यतृप्ताय ते नमः नमो दीर्घाय शुष्काय कालदष्टनमोऽस्तु ते नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः नमस्ते सर्वभक्षाय वलीमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करो भयदायिने अधो दृष्टे नमस्तेस्तु संवर्तक नमोऽस्तु ते नमो मदङ्गते तुभ्यम् निष्प्रभाय नमो नमः तपसा ज्ञानदेहाय निश्चयो गरताय च ज्ञानचिक्षुर्नमस्तेस्तु कस्य पात्मजसूनवे तुष्टो हरसि तत्क्षणात् देवासुरमनुश्चा च सिद्धविद्याधरोरगा नमः कृष्णाय नीलाय शिखिकण्डनिभाय च नमो नीलमधुकाय नीलोत्पलनिभाय च नमो देहाय दीर्घश्रुतिजताय च नमो विशालनेत्राय शुष्कोदरभयानका नमः पौरुषगात्राय स्थूलरोमाय ते नमः नमो नित्यं क्षुदार्ताय नित्यतृप्ताय ते नमः नमो दीर्घाय शुष्काय कालदष्टनमोऽस्तु ते नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः नमस्ते सर्वभक्षाय वलीमुखनमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करो भयदायिने अधो दृष्टे नमस्तेस्तु संवर्तक नमोऽस्तु ते नमो, नमो मदङ्गते तुभ्यं निष्प्रभाय नमो नमः तपसा नित्ययोगरताय च ज्ञानचिक्षुर्नमस्तेस्तु कस्य पात्मजसूनवे तुष्टो ददासिराद्यन्तुम् क्रकृदो हरसि तत्क्षणात् नमः कृष्णाय नीलाय शिखिकण्डनिभाय च नमो नीलमधुकाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्रुतिजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः पौरुषगात्राय स्थूलरोमाय ते नमः नमो नित्यं क्षुदार्ताय नित्यतृप्ताय ते नमः नमो दीर्घाय शुष्काय कालदर्ष्ट्र नमोऽस्तु ते नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः नमस्ते सर्वभक्षाय वलीमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करो भयदायिने अधो दृष्टे नमस्तेस्तु संवर्तक नमोऽस्तु ते नमो मदङ्गते तुभ्यम् निष्प्रभाय नमो नमः तपसा ज्ञानदेहाय नित्ययोगरताय च ज्ञानचक्षुर्नमस्ते स्तु कश्य पात्मजसूनवे तुष्टो ददासिराद्यन्तुम् क्रकृदो हरसि तत्क्षणात् देवासुरमनुश्च